अग्रे पश्यामि तेजो निबिडतरकलायावळी लोभनीयम् पीयूषाप्लावितोऽहम् तदनु तदुदरे दिव्यकैशोरवेशम् तारुण्यारम्भरम्यम् परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतम् नारदाद्यैः विलसदुपनिषत् सुन्दरी मण्डलैश्च नीलाभम् कुञ्चिताग्रम् घनममलतरम् संयतम् चारुभङ्ग्या रत्नोत्तम् साभिरामम् वलयितमुदयचन्द्रकैः पिञ्छजालैः मन्दारस्रन्निवीतम् तव पृथुकबरीभारमालोकयेऽहम् स्निग्धश्वेतोध्वपुण्ड्रामपि च सुललिताम् बालबालेन्दुवीथीम् हृद्यम् पूर्णानुकम्पार्णव मृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितम् नेत्रयुग्मम् विभोते सान्द्रच्छायम् विशालारुण कमलदलाकारमामुग्धतारम् कारुण्यालोकलीला शिशिरितभुवनम् क्षिप्यताम् मय्यनाथे उत्तुङ्गोल्लासिनासम् हरिमणिमुकुर प्रोलसद्गण्डपाळी व्यालोलत्कर्णपाशाञ्चित मकरमणिकुण्डलद्वन्द्वदीप्रम् उन्मीलद्दन्तपन्ति स्फुरदरुणधर छाय बिम्बाधरान्तः प्रीतिप्रस्यल्दि मन्दस्मित मधुरतरम् वक्त्रमुद्भासताम् मे बाहुद्वन्द्वेन रत्नोज्ज्वल वलयभृता शोणपाणि प्रवाळेन उपाताम् वेणुनाळीम् प्रसृत नखमयूखाम् गुळीसङ्गशाराम् कृत्वा वक्त्रारविन्दे सुमधुर विकसद्रागमुद्भाव्यमानैः शब्द ब्रह्मामृतैस्त्वम् शिशिरित भुवनैः सिञ्च मे कर्णवीथीम् उत्सर्पत्कौस्तुभश्रीतदिभिररुणितम् कोमलम् कण्ठदेशम् वक्षश्रीवत्सरम्यम् तरलतरसमुद्दीप्रहारप्रतानम् नानावर्णप्रसूनावळि किसलयिनीम् वन्यमालाम् विलोलल्लोलम्बाम् लम्बमानाम् उरसि तव तथा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैः अतिशय विकसत्सौरभा कृष्टलोकम् लीनानेकत्रिलोकी विततिमपि कृशाम् बिभ्रतम् मध्यवल्लीम् शक्राश्मन्यस्ततप्तोज्ज्वल कनकनिभम् पीतचेलम् दधानम् ध्यायामो दीप्तरश्मि स्फुटमणिरशना किङ्किणी मण्डितम् त्वाम् ऊरु चारु तवोरु घनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभम् विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्गौ आनम्राणाम् पुरस्तात् न्यसनधृत समस्तार्थपाळी समुद्गच्छायम् जानुद्वयम् च क्रमपृथुलमनोज्ञे च जङ्घे निषेवे मञ्जीरम् मञ्जुनादैरिव पदभजनम् श्रेययित्यालपन्तम् पादाग्रम् भ्रान्तिमज्जत् प्रणत जनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नखरहिमकरज्योत्स्नया चाश्रितानाम् सन्तापध्वान्तहन्त्रीम् ततिमनुकलये मङ्गलामङ्गुलीनाम् योगीन्द्राणाम् त्वदङ्गेष्वधिक सुमधुरम् मुक्तिभाजाम् निवासो भक्तानाम् कामवर्षद्युतरुकिसलयम् नाथ ते पादमूलम् नित्यम् चित्तस्थितम् मे पवनपुरपते कृष्णकारुण्यसिन्धो
हृत्वा निःशेषतापान् प्रदिशतु परमानन्द सन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वम् यदिह निगदितम् विश्वनाथ क्षमेथाः स्तोत्रम् चैतत् सहस्रोत्तरमधिकतरम् त्वत्प्रसादाय भूयात् द्वेधा नारायणीयम् श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतम् लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम् इदमिह कुरुताम् आयुरारोग्यसौख्यम् इदमिह कुरुताम् आयुरारोग्यसौख्यम् ಹರೇ ಕೃಷ್ಣ ಗುರುವಾಯೂರಪ್ಪ ನಾರಾಯಣ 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 ನಾರಾಯಣ